एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। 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 तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। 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 तद्दिनेनैव भोक्तव्यं। भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्। एकादश्या व्रतं नित्यं कर्तव्यं परमादरात्। तद्दिनेनैव भोक्तव्यं निषिद्धं वस्तु कर्हिचित्।